अथ श्री वरदवल्लभास्तोत्रम् कान्तस्ते पुरुषोत्तमः फणिपतिः शय्यासनं वाहनं वेदात्मा विहगेश्वरो यवनिका माया जगन्मोहिनी ब्रह्मेशादिसुरव्रजः सदयितस्त्वत्तदा सदासी गणः श्रीरित्येव च नामते भगवती ब्रूमः कथं त्वां वयं यस्यास्ते महिमानमात्मन इव तद्वल्लभोऽपि प्रभुर्नालं मातुमि यत्तया निरवधिं नित्यानुकूलं स्वतः तां त्वां दास इति प्रपन्न इति च स्तोष्याम्यहं निर्भयो लोकैकेश्वरि लोकनाथदयिते दान्ते दयान्ते विदन् ईशत्वत्करुणानिरीक्षणसुधा सन्दुक्षणाद्रक्षते नष्टं प्राक्ततलावतस्त्रिभुवनं सम्प्रत्यनन्तोदयम् श्रेयो न ह्यरविन्दलोचनमनः कान्ताप्रसादाद्रिते संसृत्यक्षरवैष्णवाद्वसुनृणां सम्भाव्यते कर्हि चेत् शान्तानन्तमहाविभूतिपरमं यद्ब्रह्मरूपं हरेर्मूर्तं ब्रह्म ततोऽपि यत्प्रियतरं रूपं यदत्यद्भुतं यान्यन्यानि यथा सुखं विहरतो रूपाणि सर्वाणि तान्याहुः स्वैरनुरूपरूपविभवैर्गाढोपगूढानि ते आकारत्रयसम्पन्नाम् अरविन्दनिवासिनीम् अशेषजगदीशेत्रीं वन्दे वरदवल्लभाम् कान्तस्ते पुरुषोत्तमः फणिपतिः शय्यासनं वाहनं वेदात्मा विहगेश्वरो यवनिका माया जगन्मोहिनी ब्रह्मेशादिसुरव्रजः सदयितस्त्वत्तदा सदासी गणः श्रीरित्येव च नामते भगवती ब्रूमः कथं त्वां वयं यस्यास्ते महिमानमात्मन इव तद्वल्लभोऽपि प्रभुर्नालं मातुमि यत्तया निरवधिं नित्यानुकूलं स्वतः तां त्वां दास इति प्रपन्न इति च स्तोष्याम्यहं निर्भयो लोकैकेश्वरि लोकनाथदयिते दान्ते दयान्ते विदन् ईशत्वत्करुणानिरीक्षणसुधा सन्दुक्षणाद्रक्षते नष्टं प्राक्ततलावतस्त्रिभुवनं सम्प्रत्यनन्तोदयम् श्रेयो न ह्यरविन्दलोचनमनः कान्ताप्रसादाद्रिते संसृत्यक्षरवैष्णवाद्वसुनृणां सम्भाव्यते कर्हि चेत् शान्तानन्तमहाविभूतिपरमं यद्ब्रह्मरूपं हरेर्मूर्तं ब्रह्म ततोऽपि यत्प्रियतरं रूपं यदत्यद्भुतं यान्यन्यानि यथा सुखं विहरतो रूपाणि सर्वाणि तान्याहुः स्वैरनुरूपरूपविभवैर्गाढोपगूढानि ते आकारत्रयसम्पन्नाम् अरविन्दनिवासिनीम् अशेषजगदीशेत्रीं वन्दे वरदवल्लभाम् कान्तस्ते पुरुषोत्तमः फणिपतिः शय्यासनं वाहनं वेदात्मा विहगेश्वरो यवनिका माया जगन्मोहिनी ब्रह्मेशादिसुरव्रजः सदयितस्त्वत्तदा सदासी गणः श्रीरित्येव च नामते भगवती ब्रूमः कथं त्वां वयं यस्यास्ते महिमानमात्मन इव तद्वल्लभोऽपि प्रभुर्नालं मातुमि यत्तया निरवधिं नित्यानुकूलं स्वतः तां त्वां दास इति प्रपन्न इति च स्तोष्याम्यहं निर्भयो लोकैकेश्वरि लोकनाथदयिते दान्ते दयान्ते विदन् ईशत्वत्करुणानिरीक्षणसुधा सन्दुक्षणाद्रक्षते नष्टं प्राक्ततलावतस्त्रिभुवनं सम्प्रत्यनन्तोदयम्
श्रेयो न ह्यरविन्दलोचनमनः कान्ताप्रसादाद्रिते संसृत्यक्षरवैष्णवाद्वसुनृणां सम्भाव्यते कर्हि चेत् शान्तानन्तमहाविभूतिपरमं यद्ब्रह्मरूपं हरेर्मूर्तं ब्रह्म ततोऽपि यत्प्रियतरं रूपं यदत्यद्भुतं यान्यन्यानि यथा सुखं विहरतो रूपाणि सर्वाणि तान्याहुस्वैरनुरूपरूपविभवैर्गाढोपगूढानि ते आकारत्रयसम्पन्नाम् अरविन्दनिवासिनीम् अशेषजगदीशेत्रीं वन्दे वरदवल्लभाम् कान्तस्ते पुरुषोत्तमः फणिपतिः शय्यासनं वाहनम् वेदात्मा विहगेश्वरो यवनिका माया जगन्मोहिनी ब्रह्मेशादिसुरव्रजः सदयितस्तद्दासदासी गणः श्रीरित्येव च नामते भगवती ब्रूमः कथं त्वां वयम् यस्यास्ते महिमानमात्मन इव तद्वल्लभोऽपि प्रभुर्नालं मातुमि यत्तया निरवधिं नित्यानुकूलं स्वतः तां त्वां दास इति प्रपन्न इति च स्तोष्याम्यहं निर्भयो लोकैकेश्वरि लोकनाथदयिते दान्ते दयान्ते विदन् ईशत्वत्करुणानिरीक्षणसुधा सन्दुक्षणाद्रक्षते नष्टं प्राक्तदलावतस्त्रिभुवनं सम्प्रत्यनन्तोदयम् श्रेयो न ह्यरविन्दलोचनमनः कान्ताप्रसादाद्रिते संसृत्यक्षरवैष्णवाद्वसुनृणां सम्भाव्यते कर्हि चेत् शान्तानन्तमहाविभूतिपरमं यद्ब्रह्मरूपं हरेर्मूर्तं ब्रह्म ततोऽपि यत्प्रियतरं रूपं यदत्यद्भुतं यान्यन्यानि यथा सुखं विहरतो रूपाणि सर्वाणि तान्याहुस्वैरनुरूपरूपविभवैर्गाढोपगूढानि ते आकारत्रयसम्पन्नाम् अरविन्दनिवासिनीम् अशेषजगदीशेत्रीं वन्दे वरदवल्लभाम् कान्तस्ते पुरुषोत्तमः फणिपतिः शय्यासनं वाहनम् वेदात्मा विहगेश्वरो यवनिका माया जगन्मोहिनी ब्रह्मेशादिसुरव्रजः सदयितस्तद्दासदासी गणः श्रीरित्येव च नामते भगवती ब्रूमः कथं त्वां वयम् यस्यास्ते महिमानमात्मन इव तद्वल्लभोऽपि प्रभुर्नालं मातुमि यत्तया निरवधिं नित्यानुकूलं स्वतः तां त्वां दास इति प्रपन्न इति च स्तोष्याम्यहं निर्भयो लोकैकेश्वरि लोकनाथदयिते दान्ते दयान्ते विदन् ईशत्वत्करुणानिरीक्षणसुधा सन्दुक्षणाद्रक्षते नष्टं प्राक्तदलावतस्त्रिभुवनं सम्प्रत्यनन्तोदयम् श्रेयो न ह्यरविन्दलोचनमनः कान्ताप्रसादाद्रिते संसृत्यक्षरवैष्णवाद्वसुनृणां सम्भाव्यते कर्हि चेत् शान्तानन्तमहाविभूतिपरमं यद्ब्रह्मरूपं हरेर्मूर्तं ब्रह्म ततोऽपि यत्प्रियतरं रूपं यदत्यद्भुतं यान्यन्यानि यथा सुखं विहरतो रूपाणि सर्वाणि तान्याहुस्वैरनुरूपरूपविभवैर्गाढोपगूढानि ते आकारत्रयसम्पन्नाम् अरविन्दनिवासिनीम् अशेषजगदीशेत्रीं वन्दे वरदवल्लभाम् कान्तस्ते पुरुषोत्तमः फणिपतिः शय्यासनं वाहनम् वेदात्मा विहगेश्वरो यवनिका माया जगन्मोहिनी ब्रह्मेशादिसुरव्रजः सदयितस्तद्दासदासी गणः श्रीरित्येव च नामते भगवती ब्रूमः कथं त्वां वयम्
यस्यास्ते महिमानमात्मन इव तद्वल्लभोऽपि प्रभुर्नालं मातुमि यत्तया निरवधिं नित्यानुकूलं स्वतः तां त्वां दास इति प्रपन्न इति च स्तोष्याम्यहं निर्भयो लोकैकेश्वरि लोकनाथदयिते दान्ते दयान्ते विदन् ईशत्वत्करुणानिरीक्षणसुधा सन्दुक्षणाद्रक्षते नष्टं प्राक्तदलावतस्त्रिभुवनं सम्प्रत्यनन्तोदयम् श्रेयो न ह्यरविन्दलोचनमनः कान्ताप्रसादाद्रिते संसृत्यक्षरवैष्णवाद्वसुनृणां सम्भाव्यते कर्हि चेत् शान्तानन्तमहाविभूतिपरमं यद्ब्रह्मरूपं हरेर्मूर्तं ब्रह्म ततोऽपि यत्प्रियतरं रूपं यदत्यद्भुतम् यान्यन्यानि यथा सुखं विहरतो रूपाणि सर्वाणि तान्याहुस्वैरनुरूपरूपविभवैर्गाढोपगूढानि ते आकारत्रयसम्पन्नाम् अरविन्दनिवासिनीम् अशेषजगदीशेत्रीं वन्दे वरदवल्लभाम् कान्तस्ते पुरुषोत्तमः फणिपतिः शय्यासनं वाहनम् वेदात्मा विहगेश्वरो यवनिका माया जगन्मोहिनी ब्रह्मेशादिसुरव्रजः सदयितस्तद्दासदासीगणः श्रीरित्येव च नाम ते भगवती ब्रूमः कथं त्वां वयम् यस्यास्ते महिमानमात्मन इव तद्वल्लभोऽपि प्रभुर्नालं मातुमि यत्तया निरवधिं नित्यानुकूलं स्वतः तां त्वां दास इति प्रपन्न इति च स्तोष्याम्यहं निर्भयो लोकैकेश्वरि लोकनाथदयिते दान्ते दयान्ते विदन् ईशत्वत्करुणानिरीक्षणसुधा सन्दुक्षणाद्रक्षते नष्टं प्राक्तदलावतस्त्रिभुवनं सम्प्रत्यनन्तोदयम् श्रेयो न ह्यरविन्दलोचनमनः कान्ताप्रसादाद्रिते संसृत्यक्षरवैष्णवाद्वसुनृणां सम्भाव्यते कर्हि चेत् शान्तानन्तमहाविभूतिपरमं यद्ब्रह्मरूपं हरेर्मूर्तं ब्रह्म ततोऽपि यत्प्रियतरं रूपं यदत्यद्भुतम् यान्यन्यानि यथा सुखं विहरतो रूपाणि सर्वाणि तान्याहुस्वैरनुरूपरूपविभवैर्गाढोपगूढानि ते आकारत्रयसम्पन्नाम् अरविन्दनिवासिनीम् अशेषजगदीशेत्रीं वन्दे वरदवल्लभाम् कान्तस्ते पुरुषोत्तमः फणिपतिः शय्यासनं वाहनम् वेदात्मा विहगेश्वरो यवनिका माया जगन्मोहिनी ब्रह्मेशादिसुरव्रजः सदयितस्तद्दासदासीगणः श्रीरित्येव च नाम ते भगवती ब्रूमः कथं त्वां वयम् यस्यास्ते महिमानमात्मन इव तद्वल्लभोऽपि प्रभुर्नालं मातुमि यत्तया निरवधिं नित्यानुकूलं स्वतः तां त्वां दास इति प्रपन्न इति च स्तोष्याम्यहं निर्भयो लोकैकेश्वरि लोकनाथदयिते दान्ते दयान्ते विदन् ईशत्वत्करुणानिरीक्षणसुधा सन्दुक्षणाद्रक्षते नष्टं प्राक्तदलावतस्त्रिभुवनं सम्प्रत्यनन्तोदयम् श्रेयो न ह्यरविन्दलोचनमनः कान्ताप्रसादाद्रिते संसृत्यक्षरवैष्णवाद्वसुनृणां सम्भाव्यते कर्हि चेत् शान्तानन्तमहाविभूतिपरमं यद्ब्रह्मरूपं हरेर्मूर्तं ब्रह्म ततोऽपि यत्प्रियतरं रूपं यदत्यद्भुतम् यान्यन्यानि यथा सुखं विहरतो रूपाणि सर्वाणि तान्याहुस्वैरनुरूपरूपविभवैर्गाढोपगूढानि
गाढोपगूढानि ते आकारत्रयसम्पन्नाम् अरविन्दनिवासिनीम् अशेषजगदीशेत्रीं वन्दे वरदवल्लभाम् कान्तस्ते पुरुषोत्तमः फणिपतिः शय्यासनं वाहनम् वेदात्मा विहगेश्वरो यवनिका माया जगन्मोहिनी ब्रह्मेशादिसुरव्रजः सदयितस्तद्दासदासी गणः श्रीरित्येव च नाम ते भगवती ब्रूमः कथं त्वां वयम् यस्यास्ते महिमानमात्मन इव तद्वल्लभोऽपि प्रभुर्नालं मातुमि यत्तया निरवधिं नित्यानुकूलं स्वतः तां त्वां दास इति प्रपन्न इति च स्तोष्याम्यहं निर्भयो लोकैकेश्वरि लोकनाथदयिते दान्ते दयान्ते विदन् ईशत्वत्करुणानिरीक्षणसुधा सन्दुक्षणाद्रक्षते नष्टं प्राक्तदलावतस्त्रिभुवनं सम्प्रत्यनन्तोदयम् श्रेयो न ह्यरविन्दलोचनमनः कान्ताप्रसादाद्रिते संसृत्यक्षरवैष्णवाद्वसुनृणां सम्भाव्यते कर्हि चेत् शान्तानन्तमहाविभूतिपरमं यद्ब्रह्मरूपं हरेर्मूर्तं ब्रह्म ततोऽपि यत्प्रियतरं रूपं यदत्यद्भुतम् यान्यन्यानि यथा सुखं विहरतो रूपाणि सर्वाणि तानि याहुस्वैरनुरूपरूपविभवैर्गाढोपगूढानि ते आकारत्रयसम्पन्नाम् अरविन्दनिवासिनीम् अशेषजगदीशेत्रीं वन्दे वरदवल्लभाम्।